नमस्ते प्रिय प्रेक्षकाः। अत्र श्रीमदा वेदव्यासेन विरचितायाः श्रीमद्भगवद्गीतायाः ध्यानयोगमिति 6तम अध्यायः समुद्रतः 43 श्लोकः अहमत्र पठामि। तत्रदं बुद्धिसंयोगं लभते पौर्वदेहिकं यदतेज ततो भूयः संसिद्धौ कुरु नन्दन। अथ श्लोकस्य पदच्छेदः। तत्र तं बुद्धिसंयोगं लभते पौर्वदेहिकं ययतेज ततः भूयः संसिद्धौ कुरु नन्दन। अनन्तरम् अन्वयः भो कुरु नन्दन। तत्र पौर्वदेहिकं तं बुद्धिसंयोगं लभते ततः भूयः च संसिद्धौ यदते। अन्ते सारांशश्च भगवान् कृष्णः अर्जुनं प्रति इत्थम् उपदिशति। भो कुरु नन्दन अर्जुन, पूर्वजन्मनः आर्जितः ब्रह्मज्ञानविषयकं ज्ञानम् अस्मिन् जन्मनि स्मृत्वा पुनरपि योगसिद्ध्यर्थं यज्ञं करोति च इति श्लोकस्य सारांशः। धन्यवादः।